अथ तृतीयः सर्गः। वचो विज्ञाय हनुमान् सुग्रीवस्य महात्मनः पर्वतादृश्यमूकात्तु पुप्लुवे यत्र राघवौ कपिरूपम् परित्यज्य हनुमान् मारुतात्मजः भिक्षुरूपम् ततो भेजे शठबुद्धितया कपिः ततश्च हनुमान् वाचा श्लक्ष्णया सुमनोज्ञया विनीतवदुपागम्य राघवौ प्रणिपत्य च आबभाषे च तौ वीरौ यथावत् प्रशशंस च सम्पूज्य विधिवद्वीरौ हनुमान् वानरोत्तमः उवाच कामतो वाक्यम् मृदु सत्यपराक्रमौ राजर्षिदेव प्रतिमौ तापसौ संशितव्रतौ देशम् कथमिमम् प्राप्तौ भवन्तौ वरवर्णिनौ त्रासयन्तौ मृगगणानन्यांश्च वनचारिणः पम्पातीररुहान् वृक्षान् वीक्षमाणौ समन्ततः इमाम् नदीम् शुभजलाम् शोभयन्तौ तरस्विनौ धैर्यवन्तौ सुवर्णाभौ कौयुवाम् चीरवाससौ निःश्वसन्तौ वरभुजौ पीडयन्ता विमाः प्रजाः सिंहविप्रेक्षितौ वीरौ महाबलपराक्रमौ शक्रचापनिभे चापे गृहीत्वा शत्रुनाशनौ श्रीमन्तौ रूपसम्पन्नौ वृषभश्रेष्ठविक्रमौ हस्तिहस्तोपमभुजौ द्युतिमन्तौ नरर्षभौ प्रभया पर्वतेन्द्रोऽसौ युवयोरवभासितः राज्यार्हावमरप्रख्यौ कथम् देशमिहागतौ पद्मपत्रे क्षणौ वीरौ जटामण्डलधारिणौ अन्योन्यसदृशौ वीरौ देवलोकादिहागतौ यदृच्छयेव सम्प्राप्तौ चन्द्रसूर्यौ वसुन्धरा विशालवक्षसौ वीरौ मानुषौ देवरूपिणौ सिंहस्कन्धौ महोत्साहौ समदाविवगो वृषौ आयताश्च सुवृत्ताश्च बाहवः परिघोपमाः सर्वभूषणभूषार्हाः किमर्थम् न विभूषिताः उभौ योग्यावहम् मन्ये रक्षितुम् पृथिवीमिमाम् ससागरवनाम् कृत्स्नाम् विन्ध्यमेरुविभूषिताम् इमे च धनुषी चित्रे श्लक्ष्णे चित्रानुलेपने प्रकाशे ते यथेन्द्रस्य वज्रे हेमविभूषिते सम्पूर्णाश्च शितैर्बाणैः स्तूणाश्च शुभदर्शनाः जीवितान्तकरैर्घोरैर्ज्वलद्भिरिव पन्नगैः महाप्रमाणौ विपुलौ तप्तहाटकभूषणौ खड्गावेतौ विराजेते निर्मुक्तभुजगाविव एवम् माम् परिभाषन्तम् कस्माद्वैनाभिभाषतः सुग्रीवो नाम धर्मात्मा कश्चिद्वानरपुङ्गवः वीरो विनिकृतो भ्रात्रा जगद्भ्रमति दुःखितः प्राप्तोऽहम् प्रेषितस्तेन सुग्रीवेण महात्मना राज्ञा वानरमुख्यानाम् हनुमान्नाम वानरः युवाभ्याम् स हि धर्मात्मा सुग्रीवः सख्यमिच्छति तस्य माम् सचिवम् वित्तम् वानरम् पवनात्मजम् भिक्षुरूपप्रतिच्छन्नम् सुग्रीवप्रियकारणात् ऋष्यमूकादिह प्राप्तम् कामगम् कामचारिणम् एवमुक्त्वा तु हनुमांस्तौ वीरौ रामलक्ष्मणौ वाक्यज्ञो वाक्यकुशलः पुनर्नोवाच किञ्चन एतच्छ्रुत्वा वचस्तस्य रामो लक्ष्मणमब्रवीत् प्रहृष्टवदनः श्रीमान् भ्रातरम् पार्श्वतस्थितम् सचिवोऽयम् कपीन्द्रस्य सुग्रीवस्य महात्मनः तमेव काङ्क्षमाणस्य ममान्तिकमिहागतः तमभ्यभाष सौमित्रे सुग्रीवसचिवम् कपिम् वाक्यज्ञम् मधुरैर्वाक्यैः स्नेहयुक्तमरिन्दमम् नानृग्वेदविनीतस्य नायजुर्वेदधारिणः नासामवेदविदुषः शक्यमेवम् विभाषितुम् नूनम् व्याकरणम् कृत्स्नमनेन बहुधा श्रुतम् बहुव्याहरतानेन न किञ्चिदपशब्दितम् न मुखे नेत्रयोश्चापि ललाटे च भ्रुवोस्तथा अन्येष्वपि च सर्वेषु दोषः संविदितः क्वचित् अविस्तरमसन्दिग्धमविलम्बितमद्रुतम् पुरस्थम् कण्ठकम् वाक्यम् वर्तते मध्यमस्वरम्
संस्कारक्रमसम्पन्नामद्रुतामविलम्बिता उच्चारयति कल्याणीम् वाचम् हृदयहर्षिणीम् अनया चित्रया वाचा त्रिस्थानव्यञ्जनस्थया कस्य नाराध्यते चित्तमुद्यतासेररेरपि एवम् विधो यस्य दूतो न भवेत् पार्थिवस्य तु सिद्ध्यन्ति हि कथम् तस्य कार्याणाम् गतयो नघा एवम् गुणगणैर्युक्ता यस्य स्युः कार्यसाधकाः तस्य सिद्ध्यन्ति सर्वेऽर्था दूतवाक्यप्रचोदिताः एवमुक्तस्तु सौमित्रिः सुग्रीवसचिवम् कपिम् अभ्यभाषत वाक्यज्ञो वाक्यज्ञम् पवनात्मजम् विदितानो गुणा विद्वन् सुग्रीवस्य महात्मनः तमेव चावाम् मार्गावः सुग्रीवम् प्लवगेश्वरम् यथा ब्रवीषि हनुमन् सुग्रीववचनादिह तत्तथा हि करिष्यामो वचनात्तव सत्तमा तत्तस्य वाक्यम् निपुणम् निशम्य प्रहृष्टरूपः पवनात्मजः कपिः मनः समाधाय जयोपपत्तौ सख्यम् तदा कर्तुमियेषताभ्याम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 3. सर्गः।